देवता सार्वभौमान् अखिलाण्डकोटि ब्रह्माण्डनायकान् श्री सपरिवारात्मक श्री वेदेश्वर स्वामिन् बहुपदाय यजुर्वेद प्रियान् यजुर्वेद सेवाम् अवधारयाम्। श्री गुरुभ्यो नमः। हरिः ओम्। अवधूतगं रक्षोऽवधूता अरातयोदित्यास्त्वगसि प्रदित्वा पृथिवी वेत्तु दिवस्कं फलिरसि प्रदित्वा आदित्यास्त्वग्वेत्तु धिषणासि पर्वत्या प्रदित्वा दिवस्कं फलिर्वेत्तु धिषणासि पार्वतेजी प्रदित्वा पर्वतिर्वेत्तु देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्यामधिवपामि धान्यमसि धिनुहि देवान् प्राणायत्वा पानायत्वा व्यानायत्वा दीर्घामनप्रसिद्धिमायुषेधान् देवो वः सविता हिरण्यपाणिः प्रतिगृह्णातु। हरिः ओम्।